स्वागतं सर्वेषां। नमो नमः। यः वयं किं पठितवन्तः? अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र। लेखनी, लेखनी अत्र अस्ति, लेखनी अत्र अस्ति। घटी, घटी तत्र अस्ति, लेखनी अत्र अस्ति, घटी तत्र अस्ति। घटी कुत्र अस्ति? घटी तत्र अस्ति, लेखनी कुत्र अस्ति? लेखनी तत्र अस्ति। देहली कुत्र अस्ति? देहली नगरं कुत्र अस्ति? अन्यत्र अस्ति। कुतुब मीनार कुत्र अस्ति? अन्यत्र अस्ति। वायु कुत्र अस्ति? सर्वत्र अस्ति। वायु सर्वत्र अस्ति। प्रदूषणं कुत्र अस्ति? सर्वत्र अस्ति। ईश्वरः कुत्र अस्ति? सर्वत्र अस्ति। सर्वत्र अस्ति। लॉकडाउन कुत्र अस्ति? सर्वत्र अस्ति। छात्राः एकत्र, छात्राः एकत्र। वस्तूनि एकत्र, वस्तु एकत्र। चित्रम् एकत्र। तर्हि एकैकं वाक्यं वदतु। अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र। सर्वत्र। लेखनी तत्र अस्ति। हाँ। स्वानंदी, आनंदी कुत्र अस्ति? स्वानंदी अत्र अस्ति। हाँ। आराध्य। दूरदर्शनम् अत्र अस्ति। दूरदर्शनम् अस्ति, कुत्र अस्ति? दर्शयतु। नास्ति। हाँ। आवृत्ति अत्र अस्ति। आवृत्ति अत्र अस्ति। हाँ। घड़ी अत्र अस्ति। लेखनी अत्र अस्ति, घड़ी तत्र अस्ति। लेखनी अत्र अस्ति, घटी तत्र अस्ति। हाँ। उत्तमम्। अंशित, वाक्यं वदतु। अत्र, तत्र। शर्वरी अत्र अस्ति, आह्लादः तत्र अस्ति। अंशित, माता कुत्र अस्ति? माता अन्यत्र अस्ति। अन्यत्र। मातामहः कुत्र अस्ति? मातामहः अन्यत्र अस्ति। वायु सर्वत्र अस्ति। वायु सर्वत्र अस्ति। अस्मि? पिता अन्यत्र अस्ति। पिता अन्यत्र अस्ति। आनंदी। छात्राः एकत्र उपविशन्ति। छात्राः एकत्र। हाँ। चित्र एकत्र अस्ति। चित्रम् एकत्र अस्ति। हाँ। वाक्यमस्ति? जम्बूनगरं कुत्र अस्ति? जम्बूनगरं कुत्र अस्ति? अन्यत्र अस्ति। हाँ। वाक्यम्? दिनदर्शिका तत्र अस्ति। दिनदर्शिका तत्र अस्ति। तर्हि अत्र, तत्र, कुत्र, अन्यत्र, सर्वत्र, एकत्र। स्पष्टमस्ति। बालकः, बालकस्य नाम आराध्यः। बालकः, बालकस्य नाम अंशितः। छात्रः, छात्रस्य नाम आह्लादः। युवकः, युवकस्य नाम आमोदः। बालकः, बालकस्य। चित्रं, देवः, देवस्य नाम श्रीरामः। महापुरुषः, महापुरुषस्य नाम महाराणा प्रतापः। महापुरुषः, महापुरुषस्य नाम स्वामी विवेकानन्दः। शिवाजी महाराजः, महापुरुषः, महापुरुषस्य नाम शिवाजी महाराजः। तर्हि बालकः, बालकस्य। पुस्तकं, पुस्तकस्य, पुस्तकस्य नाम भगवद्गीता। पुस्तकस्य नाम श्रीमद्भगवद्गीता। पुस्तकस्य नाम, पुस्तकस्य नाम क्रीडावल्ली। पुस्तकमस्ति, पुस्तकस्य नाम क्रीडावल्ली। देश अस्ति, देशस्य नाम भारतदेशः। दूरदर्शनमस्ति, दूरदर्शनस्य नाम सैमसंग। दूरवाणी अस्ति, दूरवाणी अनन्तरं वदामि। एतदेव वदतु। बालक, बालकस्य, छात्र, छात्रस्य, लेखकस्य नाम वदतु एकैकम्।
रामस्य पिता दशरथः रामस्य पिता दशरथः कृष्णस्य पिता वासुदेवः वसुदेवः कृष्णस्य पिता वसुदेवः हा सर्व नास्ति वाक्यं नास्ति रामस्य पुत्र लवः रामस्य पुत्रः लवः गणेशस्य पिता गणेशस्य पिता शिवः छात्रस्य नाम रमेशः छात्रस्य नाम रमेशः तर्हि छात्र छात्रस्य बालक बालकस्य लेखक लेखकस्य पुस्तकं पुस्तकस्य बालिका बालिका बालिकायाः नाम स्वानन्दी बालिका बालिकायाः नाम स्वानन्दी छात्रा छात्रा छात्रायाः नाम अस्मि छात्रा छात्रायाः नाम अस्मि मापिका मापिकायाः नाम डोम्स् मापिका अस्ति मापिकायाः नाम डोम्स् तर्हि बालिका बालिकायाः गायिका गायिकायाः नाम लता मंगेशकरः अस्ति नायिका नायिकायाः नाम वदतु नायिका न जानाति वदतु शीघ्रं कैटरीना कैफ नायिकायाः नाम कैटरीना कैफ गायिकायाः नाम नायिकायाः नाम तर्हि एकैकं वाक्यं वदतु बालिकायाः नाम छात्रायाः नाम शिक्षिकायाः नाम शिक्षिका शिक्षिकायाः नाम उत्तमं छात्रायाः नाम शर्वरी छात्रायाः नाम शर्वरी उत्तमं बालिकाः नाम स्वानन्दी बालिकायाः नाम स्वानन्दी अनन्तरं प्रथमम् एतदेव बालिका गायिका छात्रा नायिका शिक्षिका अध्यापिका अमेरिकायाः राष्ट्रपति कः अस्ति अमेरिकायाः राष्ट्रपति डोनाल्ड ट्रम्प अस्ति क्रीडिकायाः नाम सायना नेहवाल अस्ति क्रीडिकायाः नाम सायना नेहवाल अस्ति पुनः नायिकायाः नाम श्रद्धा कपूर अस्ति श्रद्धा कपूर नायिकायाः नाम श्रद्धा कपूर उत्तमम् अस्ति तर्हि बालिका बालिकायाः गायिका गायिकायाः सेविका सेविकायाः अध्यापिका अध्यापिकायाः शिक्षिका शिक्षिकायाः देवी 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 अस्ति तर्हि देव्याः नाम महालक्ष्मी देवी देव्याः नाम महालक्ष्मी पुत्री पुत्र्याः नाम स्वानन्दी पुत्री पुत्र्याः नाम स्वानन्दी भगिनी भगिन्याः नाम शर्वरी भगिनी भगिन्याः नाम शर्वरी लेखनी लेखनी लेखन्याः नाम पेंटनी लेखनी लेखन्याः नाम पेंटनी घटी घटी घट्याः नाम अजंता घटी घट्याः नाम तर्हि वदतु पुत्री पुत्री पुत्र्याः वदतु पुत्री पुत्र्याः भगिनी भगिन्याः देवी देव्याः अभिनेत्री अभिनेत्र्याः
घट्याः लेखनी लेखनी लेखन्याः लेखन्याः तर्हि एकैकं वाक्यं वदतु. शर्वरी अस्ति शर्वर्याः किमपि नास्ति पुस्तकमस्ति शर्वरी अस्ति तस्याः पुस्तकमस्ति तर्हि पुस्तकं कस्याः पुस्तकं शर्वर्याः पुस्तकम् आनन्दी आनन्द्याः भगिनी आवृत्ति आवृत्त्याः भगिनी स्वानन्दी स्वानन्द्याः भगिनी अस्मि तर्हि एवम् एकैकं वाक्यं वदतु. इ दूरवाण्याः नाम ओप्पो दूरवाणी दूरवाणी दूरवाण्याः नाम ओप्पो. अस्ति वाक्यं वदतु. घटी नाम घट्याः नाम घट्याः नाम सॅमसंग अस्ति सॅमसंग अस्ति. अंशेत् वाक्यं नास्ति. दिनदर्शिकाः नाम दिनदर्शिकायाः नाम कालनिर्णय कालनिर्णय अस्मि. भगिन्याः नाम वदतु. भगिनी अस्ति अदिति तर्हि भगिन्याः नाम अदिति. नास्ति वाक्यं. तर्हि भगिनी भगिन्याः बालिका बालिकायाः बालक बालकस्य. तर्हि अहमधुना बालक वदामि सर्वे बालकस्य. अहं बालिका वदामि सर्वे बालिकायाः. अहं भगिनी वदामि सर्वे भगिन्याः इति वदति. बालकः बालकस्य पुरुषः पुरुषस्य शिक्षकः शिक्षकस्य नायकः नायकस्य गायकः गायकस्य सेवकः सेवकस्य अध्यापकः अध्यापकस्य आरक्षकः आरक्षकस्य वैद्यः वैद्यस्य सैनिकः सैनिकस्य बालिका बालिकायाः बालिकायाः शिक्षिका शिक्षिकायाः अध्यापिका अध्यापिकायाः गायिका गायिकायाः नायिका नायिकायाः सेविका सेविकायाः अग्निपेटिका अग्निपेटिकायाः दीनदर्शिका दीनदर्शिकायाः मापिका मापिकायाः तर्हि अधुना देवी देव्याः देवी देव्याः देव्याः भगिनी भगिन्याः पुत्री पुत्र्याः आनन्दी आनन्द्याः नदी नद्याः आवृत्ति आवृत्त्याः अश्विनी अश्विन्याः स्वानन्दी स्वानन्द्याः शर्वरी शर्वर्याः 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 स्वाति स्वात्याः रेवती रेवत्याः लेखनी लेखन्याः तर्हि स्पष्टम्. अधुना संख्यां वदामः प्रथमम् अनन्तरं घटी पठामः. एकं द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकं द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकं द्वे त्रीणि चत्वारि पञ्च वदतु शीघ्रम्. एकं द्वे त्रीणि चत्वारि पञ्च एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश षट् सप्त अष्ट नव दश दश नव अष्ट दश नव अष्ट सप्त षट् सप्त षट् पञ्च चत्वारि पञ्च चत्वारि त्रीणि त्रीणि द्वे एकम् द्वे एकं द्वे एकं द्वे त्रीणि चत्वारि त्रीणि चत्वारि पञ्च षट् पञ्च षट् सप्त अष्ट सप्त अष्ट नव दश नव दश
तरी आनंदी तावत्पर्यंत संख्या वदतु एकतः दश एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश शर्वरी वदतु एकतः दशपर्यन्तं संख्या एकं एकं द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव दश तरी एकं संख्या अस्ति तरी घटीमध्ये एकं न एकवादनं कः समयः एकवादनम् एकवादनम् द्विवादनम् द्विवादनम् एकवादनम् अनन्तरं द्विवादनम् त्रिवादनम् त्रिवादनम् एकवादनं द्विवादनं त्रिवादनम् चतुर्वादनम् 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 पञ्चवादनम् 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 तथैव षड्वादनम् षड्वादनम् षड्वादनं सप्तवादनम् अष्टवादनं नव दश एकादश द्वादशवादनम् तर्हि षड्वादनं सपाद षड्वादनं सपाद षड्वादनं सपाद षड्वादनं सपाद पञ्चवादनं सपाद पञ्चवादनम् सपाद चतुर्वादनं सपाद चतुर्वादनम् सपाद त्रिवादनं सपाद त्रिवादनम् सपाद द्विवादनम् तर्हि पञ्चदश भवति तर्हि सपाद अनन्तरं सार्ध सार्ध द्विवादनं सार्ध द्विवादनम् सार्ध त्रिवादनं सार्ध त्रिवादनम् सार्ध चतुर्वादनम् सार्ध पञ्चवादनं सार्ध षड्वादनं तर्हि एकवादनं सपाद एकवादनं सार्ध एकवादनं द्विवादनं सपाद द्विवादनं सार्ध द्विवादनं त्रिवादनं सपाद त्रिवादनं सार्ध त्रिवादनं स्पष्टं घटी तर्हि अहम् एकैकं पृच्छामि कः समयः अंशित कः समयः जोरसे उच्चैः वदतु सप्तवादनं सप्तवादनम् हा आनंदी सपाद सप्तवादनम् सपाद सप्तवादनं शर्वरी सार्ध सार्ध सप्तवादनं सार्ध सप्तवादनम् आवृत्ति अष्टवादनम् अष्टवादनं आराध्य सपाद सपाद अष्टवादनं सार्ध सार्ध अष्टवादनं आह्लाद नववादन नववादनम् अस्मि सपाद नववादनं शर्वरी सार्ध सार्ध नववादनं तर्हि घटी एकम् अस्ति एकवादनं सपाद एकवादनं सार्ध एकवादनं तथैव एकवादनं द्विवादनं त्रिवादनं चतुर् पञ्च
षट् सप्त अष्ट नव दश एकादश द्वादश वादनपर्यंत 80 बालकः अस्ति बालकः गच्छति बालकः गच्छति बालकः गच्छति बालकः आगच्छति बालकः किं करोति बालकः आगच्छति बालकः गच्छति बालकः किं करोति बालकः गच्छति बालकः आगच्छति बालकः उपविशति बालकः किं करोति उपविशति बालकः उत्तिष्ठति बालकः किं करोति उत्तिष्ठति बालकः खादति बालकः किं करोति बालकः खादति बालकः पिबति बालकः किं करोति पिबति बालकः क्रीडति बालकः किं करोति बालकः क्रीडति अहं पृच्छामि बालकः किं करोति बालकः किं करोति गच्छति बालकः आगच्छति बालकः उपविशति बालकः उत्तिष्ठति खादति बालकः बालकः क्रीडति बालकः हसति बालकः हसति बालकः रोदति बालकः किं करोति बालकः रोदति बालिका बालकः बालिका बालिका गच्छति बालिका गच्छति बालिका आगच्छति बालिका हसति बालिका हसति बालिका पठति बालिका किं करोति बालिका पठति बालिका लिखति बालिका किं करोति बालिका लिखति बालिका उपविशति बालिका किं करोति बालिका उपविशति बालिका उत्तिष्ठति बालिका उत्तिष्ठति किं करोति लिखति लिखति पठति खादति पिबति खेलति क्रीडति खेलति वा क्रीडति बालिका खेलति क्रीडति तर्हि स्पष्टं बालकः बालिका बालकः गच्छति बालिका गच्छति बालकः आगच्छति बालिका आगच्छति समानमेव तर्हि एकैकं वाक्यं बालिका गच्छति बालिका गच्छति स्वानन्दी किं करोति खेलति स्वानन्दी खेलति अस्मि आगच्छति अस्मि आगच्छति बालिका कन्दुकं स्थापयति बालिका स्थापयति कन्दुकं स्थापयति बालिका पठति बालिका पठति अंशे बालिका बालकः अपि वदतु वदतु बालिका क्रीडति बालिका क्रीडति क्रीडकः क्रीडति गायकः गायति गायकः अस्ति तर्हि गायति बालकः लिखति बालकः लिखति बालकः खादति बालकः खादति नर्तकः नृत्यति नर्तकः नृत्यति बालकः पठति
पठति बालकः पठति उत्तमम् शर्वरी अस्ति अस्मि पुस्तकं पठति अस्मि पठति किं पठति पुस्तकं पठति स्वानंदी पश्यति स्वानंदी पश्यति घटीं पश्यति दूरदर्शनं पश्यति सिंह गर्जति सिंह गर्जति शिक्षिका पाठयति शिक्षिका पाठयति दुग्धं पिबति दुग्धं पिबति बालः दुग्धं पिबति वदतु वाक्यं बालकः देवालयात् आगच्छति बालकः देवालयात् आगच्छति बालकः गृहम् आगच्छति बालकः गृहम् आगच्छति नास्ति शर्वरी आगच्छति गच्छति एव वदतु स्वानंदी गच्छति अस्मि आगच्छति अस्मि उत्तिष्ठति अस्मि उपविशति किमपि वाक्यं स्वानन्दी आगच्छति स्वानंदी आगच्छति बालकः देवस्य ईश्वरस्य पूजां करोति बालकः ईश्वरस्य पूजां करोति बृहत् वाक्यमस्ति बालस्य तर्हि गच्छति आगच्छति स्पष्टं तर्हि बालकः गच्छति बालिका गच्छति अहं गच्छामि अहं गच्छामि अहं आगच्छामि अहं आगच्छामि अहं लिखामि अहं पठामि अहं गायामि अहं हसामि अहं रोदिमि अहं उपविशामि अहं उत्तिष्ठामि तर्हि अहं क्रीडामि तर्हि अहं गच्छामि अहम् आगच्छामि अहं लिखामि अहं पठामि अहं हसामि तर्हि अहम् एकैकं वाक्यं वदतु किं किं करोतु अहं गच्छामि अहं खादामि अहं पिबामि अहं पिबामि पिबामि अहं गृहम् आगच्छामि अहं क्रीडामि अहं क्रीडामि किं करोति अहम् आगच्छति अहम् आगच्छामि अहं तर्हि मी अहं लिखति अहं लिखामि अहं लिखामि अहं दिनदर्शिका पश्यामि अहं दूरदर्शिकां पश्यामि अहं गायामि अहं गायामि अहं गायति अहं हसामि अहं हसामि अहं रोयामि रोदिमि उत्तमं शर्वरी किं करोति अहं हसामि मंशीर अहं ताडयामि तर्हि अहं मी बालकः बालिका ती स्पष्टं तर्हि धन्यवादः श्वः पुनर्मिलामः